नमः श्री यतिराजाय विवेकानंद सूरये सच्चित्सुख स्वरूपाय स्वामिने ॐ यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्यास्वरूपान्तां शारदां प्रणमाम्यहम्। नमः श्रीशङ्करानन्द गुरुपादाम्बुजन्मने सविलासमहामोह ग्राहग्रासैककर्मणे। आरम्भं कुर्मः। यदि धनु अस्पष्टता अस्ति चेत् वदन्तु, नो चेत् अनुवर्तयामि। सम्यक् अस्ति। हा? सम्यक् अस्ति। हा, अस्तु। अस्तु, महान् कालः जातः, मध्ये विच्छित्य आसीत्। इदानीम् अग्रे अनुवर्तयामः। आम्। भवन्तः पूर्वं वृत्तं स्मरन्ति इति चिन्तयामि। तत्र पञ्चदश्यां चतुर्थे प्रकरणे स्मः वयं। चतुर्थं प्रकरणं भवति द्वैतविवेकप्रकरणमिति। द्वैतविवेकप्रकरणे जीवेन ईश्वरेण च सृष्टं द्वैतं विभज्य प्रदर्शितम्। ईश्वरः जगतः स्रष्टा इति प्रसिद्धम्। तदर्थम् अस्मिन् प्रकरणे आदौ ईश्वरः कथं जगत् सृजति इत्यस्मिन् विषये अनेकानि वाक्यानि उद्धृत्य दर्शितवान्। ततः जीवस्य स्रष्टृत्वं कथम् इति प्रश्नः समुद्भूतः। तत्र एवमुक्तं, सर्वस्यापि अस्य प्रपञ्चस्य भोग्यत्वात् वस्तुस्वरूपमात्रम् ईश्वरेण सृज्यते। तत्र भोग्यत्वाकारः तत्तज्जीवेन सृष्टः। अत एव एकं वस्तु सर्वेषां समानतया भोग्यविषयो न भवति। हृष्यत्येको मणिं लब्ध्वा इत्यादिना सः अर्थः उक्तः। तथा च जीवः ईशसृष्टे अस्मिन् प्रपञ्चे भोग्यत्वं सृष्टवान् इति द्वैतस्य, जीवसृष्टद्वैतस्य विवरणं कृतम्। अनन्तरं जीवसृष्टम् इदं द्वैतं शास्त्रीयम् अशास्त्रीयम् इति विभागः प्रदर्शितः। तत्र आत्मब्रह्मविचाराख्यं शास्त्रीयं मानसं जगत् इत्यादिना शास्त्रीयं द्वैतमुक्तम्। अनन्तरं शास्त्रीयं द्वैतं यद्यपि उपादेयं, तथापि शास्त्रं किमर्थं? तत्त्वज्ञानोत्पादनाय। अतः तत्त्वज्ञानोत्पत्तिपर्यन्तं शास्त्रस्य अथवा शास्त्रीयस्य द्वैतस्य उपादानं। तत्त्वबोधः जातश्चेत् ततः परं शास्त्रस्य अथवा शास्त्रीयस्य द्वैतस्य उपयोगो नास्ति इति अन्ते उक्तं। तावता 50 श्लोकाः सम्पन्नाः। ततः परं बोधादूर्ध्वं च तद्धेयं जीवन्मुक्तिप्रसिद्धये कामादिक्लेशबन्धेन युक्तस्य न हि मुक्तता इत्यागतम्। इदानीं दृश्यते खलु? आम्, सम्यक् अस्ति इदानीं।
एवं एतावान् विषयः जातः। जीवसृष्टं द्वैतं शास्त्रीयम् अशास्त्रीयमिति द्विविधम् इति उक्तम्। 51तमः श्लोकः बोधादूर्ध्वञ्च तद्धेयं जीवन्मुक्तिप्रसिद्धये कामादिक्लेशबन्धेन युक्तस्य नहि मुक्तता इति वर्तते। एवम् अयं विषयः प्रसक्तः। ननु तत्त्वबोधात् प्राङ् निवार्यम् इत्यभिधानात् उत्तरकालम् अस्य स्वीकार्यता स्यात् इति। पूर्वम् अयं श्लोकः आसीत् 50तमः श्लोकः उभयं तत्त्वबोधात् प्राक् निवार्यं बोधसिद्धये शमस्समाहितत्वञ्च साधनेषु श्रुतं यतः। जीवसृष्टं द्वैतं शास्त्रीयम् अशास्त्रीयमिति द्विविधं। तत्र अशास्त्रीयं द्वैतं पुनर्द्विविधं। तीव्रं मन्दं चेति कामक्रोधादिकं तीव्रं मनोराज्यं मन्दम् इति द्वैविध्यं प्रदर्शितम्। तत्र कामक्रोधादिकं वा भवतु अथवा मनोराज्यं वा एतदुभयं तत्त्वज्ञानात् पूर्वम् अवश्यं निवार्यम्। यतः शमस्समाहितत्वञ्च, शमः अर्थात् अन्तरिन्द्रियनिग्रहः शमः इत्युच्यते, समाहितत्वञ्च साधनेषु श्रुतम्। उपनिषत्सु अनेकानि वाक्यानि पश्यामश्चेत् तत्र मुमुक्षोः साधनानि उक्तानि। यथा शान्तो दान्त उपरतस्तितिक्षुः श्रद्धावित्तः समाहितो भूत्वा आत्मन्येवात्मानं पश्येत् इति वर्तते। तत्र शान्तः दान्तः अर्थात् शमः दमः उपरतिः तितिक्षा श्रद्धा समाधानम् इत्येवं मुमुक्षोः विशेषणानि उक्तानि। एतानि अवश्यं भवेयुः। अर्थात् सः शान्तः भवेत्, समाहितः भवेत्। शान्तिः शमः अथवा समाधानम् एतत् सर्वं कदा सिद्ध्यति इति चेत् प्रागुक्तस्य मनोराज्यस्य वा अथवा कामक्रोधादिर्वा अभावे एव। तत्र कामक्रोधादयः प्रसिद्धाः सन्ति। मनोराज्यम् इत्यस्य अयमर्थः एतत् पूर्वमेव उक्तं। विषयाणाम् अभावेपि स्वयमेव मनसि तं विषयं प्रति या चिन्ता प्रवर्तते तत् मनोराज्यम् इत्युच्यते। स्वयं किञ्चित् वस्तु इच्छति, तन्न प्राप्यते, किन्तु प्राप्तुम् इच्छा तु वर्तते। तदा तस्य वस्तुनः अभावेपि स्वयमेव किञ्चित् मनसि कल्पयित्वा तद्वस्तु अस्ति इव अनुभवति। एतत् मनोराज्यं स्वमनसा कल्पितम् इत्युच्यते। इदमपि तत्त्वज्ञानपर्यन्तं निवार्यम्। अर्थात् मनोराज्यमपि मनस्पुनः नागच्छेत्, कामक्रोधादयोपि न भवेयुः इत्युक्ते सति एतावत् पूर्वमुक्तं। ततः शङ्का जाता, तत्त्वज्ञानात् पूर्वम् एतदुभयं न भवेत् इति तु अङ्गीकुर्मः। तत्त्वबोधात् प्राक् इत्युक्तत्वात् तर्हि तत्त्वज्ञानं यदा उत्पन्नं, श्रवणादिसाधनानि अनुष्ठितानि, तत्त्वज्ञानं च उत्पन्नं चेत् तर्हि फलं तु सिद्धं। तत्त्वज्ञानमेव फलमासीत्, तच्च फलं सिद्धं चेत् ततः परं तदुभयं स्वीकर्तुमपि शक्यम्। यतः फलम् उत्पन्नं, तर्हि साधनानुष्ठानम् इतः परं नास्ति। शमः समाधानम् इत्यादि यानि साधनानि, तेषाम् अपेक्षा इदानीं नास्ति। तर्हि कामक्रोधादयः अथवा मनोराज्यम् अनयोः उभयोरपि स्वीकारः भवितुमर्हति तत्त्वज्ञानोत्तरम् इति काचित् शङ्का। तदा अनेन श्लोकेन समाधानमुच्यते। बोधादूर्ध्वञ्च तद्धेयं जीवन्मुक्तिप्रसिद्धये। तत्त्वज्ञानं जातं चेदपि कामक्रोधादयस्तु अवश्यं नैव भवेयुः। एवं मनोराज्यमपि बोधादूर्ध्वञ्च तद्धेयं। बोधात् तत्त्वज्ञानोत्पत्तेः परमपि
तदुभयं यत् जीवसृष्टम् अशास्त्रीयं द्वैतं तदवश्यं हेयं त्यक्तव्यमेव पूर्वदेव। किमर्थं सः त्यागः इतोपि अनुवर्तनीयः इति चेत् जीवन्मुक्तिप्रसिद्धये। शास्त्रे मुक्तिः द्विविधा प्रतिपादिता, जीवन्मुक्तिः विदेहमुक्तिश्च। अनयोः का भेदः इति चेत् मुक्तिः इत्यस्य कोऽर्थः अविद्यानिवृत्तौ स्वस्वरूपेण यदवस्थानं तदेव मोक्षः। अविद्या कदा निवर्तते? विद्यायाः अर्थात् ज्ञाने, ज्ञानस्य उत्पत्तौ अथवा विद्यायाः उत्पत्तौ अविद्या अथवा ज्ञानं निवर्तते। तर्हि यदा विद्या उत्पन्ना तदा अविद्या निवर्तते। अविद्या निवृत्तौ अविद्या कार्याणामपि अवश्यं निवृत्तिः, यतः कारणाभावे कार्यं नैव तिष्ठति। अविद्यायाः यानि कार्याणि तानि सर्वाण्यपि नश्यन्ति कारणस्य अविद्यायाः नाशे। अविद्या तु नष्टा ज्ञानेन, तस्मात् अविद्या नश्यति, अविद्या कार्याण्यपि नश्यन्ति। किन्तु अविद्या कार्याणां नाशेपि येन कर्मणा इदं शरीरं प्रारब्धं वर्तते तत्कर्म ज्ञानोत्पत्तौ सत्यामपि तथा झटिति न नश्यति, आरब्धत्वादेव। अतः प्रारब्ध कर्म व्यतिरिक्तं संचितं कर्म ज्ञानेन नश्येत्, किन्तु प्रारब्धं कर्म तु तथैव तिष्ठति। भोगेनैव प्रारब्धकर्मणः क्षयः, उपायान्तरं नास्ति। अतः ज्ञानं यदा कदापि वा उत्पद्यतां तावता प्रारब्धकर्मणः अथवा तदुत्थितस्य शरीरस्य नाशो नास्ति। उदाहरणार्थं कस्यचित् 80 वर्षाणि आयुः, तस्य 20 वर्षे एव ज्ञानम् उत्पन्नम् इति चिन्तिताम्, 20 वर्षे। तर्हि इदानीमेव सः मुक्तो भवति वा? यदा ज्ञानं जातं तर्हि अविद्या नष्टा, मुक्तः इति चेत् संचितकर्मणां नाशेपि प्रारब्धकर्म तावता न नश्यति। श्रुतौ अर्थात् छान्दोग्योपनिषदि तस्य तावदेव चिरं यावन्न विमोक्ष्ये अथ संपत्स्ये इत्युक्तम्। तस्य तावान् विलम्बः अवश्यं भवति, तस्य नाम ज्ञानिनः। कियान् विलम्बः इत्युक्तौ यावन्न विमोक्ष्ये, यावत्पर्यन्तं प्रारब्धकर्मणः उत्थितं शरीरम् इदं न नश्यति तावान् विलम्बस्तु अवश्यं भवति। ततः परम् अथ संपत्स्ये, ततः परं शरीरपाते प्रारब्धकर्मणा उत्थितस्य अस्य शरीरस्य नाशे अथ संपत्स्ये विदेहमुक्तो भवति। तर्हि प्रारब्धकर्मपर्यन्तं ज्ञानिनः या अवस्था, सा कीदृशी अवस्था इति चेत् सा जीवन्मुक्तिः इत्युच्यते। जीवन्नेव सः मुक्तः। जीवति मुच्यते, जीवनं मोक्षः एतदुभयं परस्परं विरुद्धं खलु। यतः मुक्तिर्नाम आत्मव्यतिरिक्तस्य सर्वस्यापि, अर्थात् अनात्मनः सर्वस्मादपि यदा विमोको जातः तदा बन्धो नास्ति, तदा मुक्तः इति वक्तुं शक्यते। किन्तु प्रारब्धकर्मोत्थं शरीरं यावदस्ति तावत् शरीरसम्बन्धः वर्तते। एवं तस्य शरीरपदेन सूक्ष्मशरीरमपि ग्राह्यं, तत्र प्राणाः अपि सन्ति। एवञ्च सदा जीवति, प्राणां धरति। अयं मुक्तः इति कथं वक्तुं शक्यते इति चेत् जीवन्नपि तस्य जीवतः पुरुषस्य अर्थात् ज्ञानिनः इतरेषाम् अनात्मनां सम्बन्धो न भवति। तत्र शास्त्रे विस्तरेण तस्य ज्ञानिनः स्वरूपं प्रतिपादितं। यथा गीतायां स्थितप्रज्ञः इत्युच्यते, गुणातीतः इत्युच्यते, एवम् अनेके शब्दाः सन्ति। तैः शब्दैः यः जीवन्मुक्तः विहितः सः वस्तुगत्या अर्थात् तस्य दृष्ट्या सः न जीवति। अहं प्राणान् धरामि, जीवामि इति नैव सः मन्यते, नैव किञ्चित् करोमि इति युक्तो मन्येत तत्त्ववित् इत्युक्तरीत्या तत्त्ववित् सः अहं जीवामि, अहं पश्यामि, अहं प्राणान् धरामि, इदं मम शरीरम्
इत्येवम् अहमिदं ममेदमिति योऽयं सर्वस्यापि प्राणिनः अभिमानः सः तस्य ज्ञानिनः नास्ति। तथापि प्रारब्धकर्मणः सत्त्वात् सः इतरेषां दृष्ट्या सशरीरो भूत्वा तिष्ठति, तस्य दृष्ट्या तु सः सशरीरोऽपि अशरीरः। इयं या अवस्था वर्तते इयं शास्त्रे जीवन्मुक्तिः इत्युक्ता। ततः परं विदेहमुक्तिः। तर्हि जीवन्मुक्तः यदा सः तिष्ठति तं जीवन्मुक्तं ज्ञानिनं सर्वे अनुसरन्ति। सः कथं करोति, किमाचारः कथं चैतान्, यथा स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव इति स्थितप्रज्ञस्य लक्षणं पृष्टम् अर्जुनेन। एवमेव गुणातीतः कथं भवति इत्यपि पृष्टम्। तथा च तानि यानि लक्षणानि भवन्ति अस्य ज्ञानिनः, तानि लक्षणानि इतरैः उपादीयन्ते। अत एव भाष्यकारेण योऽयं ज्ञानी सिद्धः इत्युच्यते। अस्य लक्षणानि, सिद्धस्य यानि लक्षणानि तानि साधकस्य साधनानि भवन्ति। तस्मात् अयं कथं व्यवहरेत्, अयं ज्ञानी कथं व्यवहरेत् इत्युक्तौ पूर्वं यथा तत्त्वज्ञानार्थं साधनानुष्ठाने सः प्रवृत्तः आसीत्, शमः दमः इत्यादिकं, तानि साधनानि इदानीमपि अवश्यं भवेयुः। तदुच्यते बोधादूर्ध्वं च तद्धेयं जीवन्मुक्तिप्रसिद्धये। अन्यथा सा जीवन्मुक्तिरेव न भवति। अन्यथा इत्यस्य अयमर्थः शमदमादीनां साधनानाम् अभावे कामक्रोधादीनां सत्त्वे तदानीं तु सः जीवन्मुक्तः भवितुं नार्हति। तस्मात् अवश्यं जीवन्मुक्तिप्रसिद्धये उभयविधं तत् अशास्त्रीयं द्वैतं हेयं त्यक्तव्यम्। तस्य विवरणं क्रियते। उक्तमर्थं व्यतिरेकमुख्येन दृढयति। अर्थात् कामादीनाम् अभावे सः जीवन्मुक्तः, कामादीनां सत्त्वे तु सः बद्ध एव। कामादिक्लेशबन्धेन युक्तस्य न हि मुक्तता। कामादिरूपो यः क्लेशः स एव बन्धः। कामः क्रोधः, तत्र त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामः क्रोधस्तथा लोभः तस्मादेतत् त्रयं त्यजेत् इति त्रीणि गणितानि। क्वचित् द्वयोरपि तत्रापि प्रामुख्येन द्वयोः गणना क्रियते। शक्नोति हैव यः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं सयुक्तस्य सुखी नरः इति कामक्रोधयोः त्यागः उक्तः भगवता। एवं कामः क्रोधः अथवा कामः क्रोधः लोभः अथवा कामः क्रोधः लोभः मदः मोहः मात्सर्यम् इत्येवं ते दोषाः गणिताः सन्ति। ते दोषाः अवश्यं त्यक्तव्याः। ते दोषाः यदि सन्ति, ते दोषाः अवश्यं अस्मिन् पुरुषे क्लेशम् उत्पादयन्ति। अत एव ते क्लेशाः इत्युच्यन्ते। योगशास्त्रे अविद्या अस्मिता रागद्वेषाभिनिवेशाः पञ्चक्लेशाः इत्युक्ताः। तत्र अविद्या अस्मिता रागः कामः स एव उच्यते। द्वेषस्तु द्वेषः प्रसिद्धः। एवञ्च एते दोषाः यदि सन्ति अवश्यं पुरुषं क्लिश्नन्ति, अत एव बध्नन्ति, बन्धं जनयन्ति। बन्धो नाम कः? तत्र उच्यते सर्वस्यापि बन्धस्य जननी वर्तते अविद्या। अतः सा एव बन्धः, अविद्यैव बन्धः। तस्मात् अविद्यास्तमयो मोक्षः सा च बन्ध उदाहरतः इत्युक्तम्। मोक्षो नाम कः? अविद्यास्तमयो मोक्षः, अविद्यानिवृत्तिः। बन्धो नाम कः? सा च बन्ध उदाहरतः, अविद्यैव बन्धः। कुतः? अविद्या एव सर्वमपि बन्धं जनयति। अविद्या एव सर्वस्यापि अनर्थस्य मूलम्। तस्मात् अविद्याजन्यः कामादिरूपः दोषः सोऽपि बन्ध एव। ते दोषाः यदि वर्तन्ते तर्हि तैः दोषैः बद्धः सः पुरुषः कथं मुक्तः स्यात्? मुक्तः इत्युक्तौ सर्वदोष निर्मुक्तः। मुक्तोपसृप्य व्यपदेशात् इति वर्तते ब्रह्मसूत्रे एकं सूत्रं। ये अविद्यादि दोषैः निर्मुक्ताः तैः उपसृप्यं ब्रह्म इति तदर्थः।
तथा च ब्रह्मणः उपसर्पणं ब्रह्मप्राप्तिः मोक्षः स च मोक्षः कामादिदोषाणां सत्त्वे न सिद्ध्यति। अतः जीवन्मुक्तिसिद्ध्यर्थम् अवश्यं कामादयः हातव्याः इत्युक्तम्। ततः शङ्का क्रियते, ननु जन्मादिसंसारात् उद्विग्नस्य आत्यन्तिकपुरुषार्थरूपया देहमुक्त्यैव अलम् किमनया आपातिकया जीवन्मुक्त्या इति शङ्कते। अरे जीवन्मुक्तिः किमर्थम् अपेक्षते, किमर्थं सा प्राप्तव्या? यतः अयं तु जन्मादिसंसारात् उद्विग्नः, अयं नाम अयं मुमुक्षुः साधकः, अयं तु पुनः पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनम् इति पुनः पुनः प्रवृत्तस्य अस्य जननमरण संसार रूपस्य जननमरण प्रवाह रूपस्य संसारस्य निवृत्त्यर्थं तस्माद् उद्विग्नः कथञ्चिद्वा केनचिद्वा उपायेन अहम् अस्मात् संसारात् विमुक्तो भवेयम्, अतः पुनर्जन्म मम मा भूत्, पुनर्मरणं मा भूत्, यतः जातस्य ध्रुवं मृत्युः, अतः जननं वा मरणं वा मम मा भूत् इत्येवम् इच्छन् सः ज्ञानप्राप्तिमिच्छति, अत एव श्रवणादि साधनेषु प्रवर्तते। एवं स्थितस्य मुख्यं लक्ष्यं किम् इति चेत् पुनर्जन्माभावः, ब्रह्मरूपेण अवस्थानं, ब्रह्मरूपेण अवस्थानं तदेव मोक्षः, तस्य प्राप्त्यर्थम् अस्य प्रवृत्तिः। तत् किं भवति? शरीरस्य सत्त्वे तु न भवति, शरीरमपि अविद्यायाः कार्यमेव, तस्मात् अविद्यायाः तत् कार्याणां वा सर्वात्मना निवृत्तौ यत् केवलेन स्वस्वरूपेण ब्रह्मात्मना अवस्थानं मुक्तिः, सा अनेन प्राप्तव्या, सा एव अनेन अभिलषिता। तर्हि मध्ये जीवन्मुक्तिः किमर्थम् अपेक्षणीया? जीवन्मुक्तिः भवतु मा भवतु, यल्लक्ष्यं वर्तते विदेहमुक्तिरूपं मुख्यं लक्ष्यं तन्मया प्राप्तव्यम् इत्येव मुमुक्षुः इच्छति। अतः जीवन्मुक्त्यर्थं कामादिदोषाः त्यक्तव्याः इति कुतः इति प्रश्नः। विदेहमुक्त्यैव अलम् किमनया आपातिकया जीवन्मुक्त्या इति शङ्कते। मध्ये कस्मिंश्चित् किञ्चित् कालपर्यन्तं या मुक्तिः इति पदेन उच्यते जीवन्मुक्तिः, सा कुतः अपेक्षणीया इति तस्य शङ्का। जीवन्मुक्तिरियं मा भूत्, इयं जीवन्मुक्तिः मा भूत् किमनेन अन्तर्गुणा इत्युच्यते। मुख्यं लक्ष्यं वर्तते विदेहमुक्तिः, विदेहमुक्तिः प्राप्तव्या, सा च अवश्यं प्राप्यते यतः ज्ञानम् उत्पन्नम्। अतः ज्ञानी विदेहमुक्तिमेव अभिलषति, किं तस्य जीवन्मुक्त्या। जन्माभावे त्वहं कृति, जन्माभावः पुनर्जन्म न स्यात्, पुनर्जन्म न स्यात् इत्युक्तौ इदानीं तु जननं जातमेव, मरणमपि अग्रे अवश्यं भविष्यति, मरणानन्तरं पुनर्जन्म नास्ति, तदेव इह अपेक्षितं। पुनर्जननाभावः पुनः मरणाभावश्च, तावता अहं कृति, अहं कृति कृतकृत्य, अहं नाम कश्चित् ज्ञानी, सः ज्ञानी विदेहमुक्तिम् अवश्यं प्राप्स्यति, तेन कृतकृत्यो भवति, जीवन्मुक्तिः कुतः इति शङ्का। तदा उच्यते एवं न वक्तव्यं, तर्हि जन्मापि तेस्त्वेव स्वर्गमात्रात् कृती भवान्। तस्य विवरणं कुर्वन्ति व्याख्यानकाराः। ऐहिकभोगनिवृत्तिभयात् जीवन्मुक्तित्यागे आमुष्मिकभोगनिवृत्तिभयात् विदेहमुक्तिरपि त्याज्या स्यात् इति प्रतिबन्ध्या परिहरति। ऐहिकभोगनिवृत्तिभयात् जीवन्मुक्तित्यागे, जीवन्मुक्तिः मा भूदिति पूर्वपक्षी किमर्थं कथयति इत्युक्तौ, जीवन्मुक्त्यर्थं कामादिदोषाः त्यक्तव्याः, कामादि त्यागे सति तर्हि कामितम् अर्थात् इष्टं फलं किमपि न लभ्यते,
इष्टं फलं प्राप्तव्यमस्ति। यतः तथा इष्टफलेषु आसक्तश्चेत् परमपुरुषार्थः न प्राप्यते इति तु भयं नास्ति, ज्ञानमुत्पन्नं। तस्मात् ततः परं ज्ञानप्राप्तेः पश्चात् ऐहिकभोगः प्राप्तव्यः, दोषो नास्ति। यदि कामक्रोधादयः त्यज्यन्ते तर्हि सुतराम् ऐहिकभोगस्य तिरस्कारः कृतो भवति, तन्मास्तु इति तस्य आशयः पूर्वपक्षिणः। तदा सिद्धान्ति वदति एवं कथं स्यात्, यतः ऐहिकभोगः निवर्तते इति भयात् जीवन्मुक्तिः मा भूदिति यदि भवान् वदति तर्हि एवमपि वक्तुं शक्यते, आमुष्मिकभोगनिवृत्तिभयात् विदेहमुक्तिरपि त्याज्या। तर्हि भवान् एवमपि वक्तुं शक्नोति, एवं वदतु। एवं वदतु इत्यस्य अर्थः मरणानन्तरं विदेहमुक्तिः भवति, विदेहमुक्तिः भवतु इत्यपि आशा मास्तु। कुतः? विदेहमुक्तिः यदि भवति तर्हि ततः परं संसारो नास्ति। विदेहमुक्त्यभावे तु पूर्ववदेव सः स्वकर्मफलम् अनुभवितुं, यथा कर्मफलं स्वर्गः, तर्हि स्वर्गम् अनुभवति सः, तस्य आमुष्मिकभोगः वर्तते विदेहमुक्तेरभावे। यदि विदेहमुक्तिं प्राप्तवान् ततः परं तु कर्मफलस्य अनुभवो नास्ति। तेन कर्मफलभूतस्य स्वर्गस्य अनुभवो न स्यात् इति भयात् विदेहमुक्तिरपि मास्तु इत्यपि भवान् वक्तुं शक्नोति। ऐहिकभोगनिवृत्तिभयात् यदि जीवन्मुक्तिं निराकरोति तर्हि आमुष्मिक स्वर्गफल त्यागभयात् विदेहमुक्तिरपि मास्तु इत्यपि भवान् वक्तुं प्रभवति। नाम यद् मुख्यं फलं प्राप्तव्यमिति पूर्वमुक्तं तदेव त्यक्तं भवति। ऐहिकभोगनिवृत्तिभयात् जीवन्मुक्तित्यागे आमुष्मिकभोगनिवृत्तिभयात् विदेहमुक्तिरपि त्याज्या स्यात् तव इति प्रतिबन्ध्या परिहरति। तर्हि जन्मापि तेस्त्वेव, तर्हि ते जन्मापि अस्तु। यथा ऐहिकभोगः इष्यते तथैव पुनः जन्मापि इष्यताम्। स्वर्गमात्रात् कृती भवान्, जन्मापि अस्तु इत्यस्य कोऽर्थः? तर्हि कृतकृत्यता जाता वा तावता, मरणं जातं पुनर्जन्म तथा न, स्वर्गमात्रात् कृती भवान्। यथा जन्माभावे त्वहं कृति इत्युक्तं, तद्वदेवमपि उच्यताम्। मरणानन्तरं स्वर्गः प्राप्तः, तावता भवान् कृतकृत्यो भवतु। विदेहमुक्तिर्वा किमर्थं भवता इष्टव्या? तदा अग्रिमः श्लोकः प्रतिबन्धी मोचनं शङ्कते। एवं शङ्कते पूर्वपक्षतः प्रतिबन्ध्या पूर्वम् उत्तरं दत्तं, तर्हि जन्मापि तेस्त्वेव इति। तथा प्रतिबन्धी प्रकृते भवितुं नार्हति, यतः स्वर्गमात्रादहं कृतकृत्यः, स्वर्गं प्राप्य अहं कृतकृत्यो भवेयम् इति तावता कृतकृत्यता नास्ति। यतः स्वर्गः मया नेष्यते, स्वर्गे दोषः वर्तते। स्वर्गे इत्यस्य कोऽर्थः? कर्मफले, कर्मफले दोषः वर्तते इति सः पुनर्वदति। क्षयातिशयदोषेण स्वर्गो हेयो यदा तदा स्वयं दोषतमात्मायं कामादिः किन्न हीयते। एवमुच्यते, क्षयातिशयदोषेण स्वर्गः हेयः यदा। पूर्वपक्षे एवं वदति, स्वर्गः हेयः कुतः? क्षयातिशयदोषेण। स्वर्गे स्वर्गः यद्यपि एकम् उत्कृष्टं फलं वर्तते, तथापि परमपुरुषार्थं मोक्षं यः इच्छति तेन स्वर्गोऽपि त्यक्तव्यः भवति। तत्रापि दोषः अस्ति। के ते दोषाः? तत्र सांख्यकारिकायाम् उच्यते, दृष्टवदानुश्रविकः, दृष्टवत् आनुश्रविकः स ह्यविशुद्धिक्षयातिशययुक्तः। अर्थात् दृष्टैः उपायैः दुःखनिवृत्तिर्यथा न भवति। लोके ये दृष्टाः उपायाः सन्ति दुःखनिवृत्त्यर्थं, यथा रोगे सति औषधस्वीकारः इत्येवम्,
ते यथा आत्यन्तिकदुःखनिवृत्तिं प्रति हेतवो न भवन्ति एवं वेदप्रतिपाद्यः स्वर्गादिफलसाधनभूतः यागादिरपि तथैव यागादिरपि आत्यन्तिकदुःखनिवृत्तेः न कारणम्। कुतः? कः तत्र दोषः? अविशुद्धिक्षयातिशययुक्तः इति तत्र उक्तम्। अविशुद्धिः, क्षयः, अतिशयः। कः अर्थः? स्वर्गरूपे फले प्रथमतः अशुद्धिर्वर्तते इति ते वदन्ति। न वेदान्तिनां रीत्या एवं भवति इति न, साङ्ख्याः तथा आपादयन्ति। तत्र पशुवधादिकं कृत्वा स्वर्गः प्राप्तव्यः, सः एको दोषः। अनन्तरम् अविशुद्धिक्षयः, किं स्वर्गरूपं फलं नित्यं भवति वा? अवश्यं नश्यति। मुण्डकोपनिषदि उक्तरीत्या ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति। स्वर्गफलप्राप्तेः फला भोगानन्तरं, स्वर्गफलप्राप्तेः अनन्तरं पुनरेव ते इमं लोकं हीनतरं वा विशन्ति। एवं नाकस्य पृष्ठे ते सुकृतेन भूत्वा इमं लोकं हीनतरं वा विशन्ति। ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति इति गीतायां। तथा च क्षयः वर्तते स्वर्गरूपस्यापि फलस्य। अनन्तरम् अतिशयः वर्तते। एकस्मात् कर्मफलात् अपरं कर्मफलम् उत्कृष्टं भवति, ततोपि अन्यत् फलम् उत्कृष्टं भवति इत्येवं कर्मफले भेदः वर्तते, तारतम्यमस्ति। तस्मात् तेन कर्मणा आत्यन्तिकदुःखनिवृत्तिर्न भवति इति साङ्ख्यैः उच्यते। तद्वदिहापि क्षयातिशयदोषेण स्वर्गः हेयः। पूर्वपक्षियो वदति अहं स्वर्गं नेच्छामि, यतः तत्र तु क्षयदोषः वर्तते, क्षीयते, तत् स्वर्गः क्षीयते। एवम् अतिशयरूपः दोषः, अशुद्धिः इति अपरः दोषः प्रायुक्तः। तस्मात् स्वर्गः मया नेष्यते। तावता भवान् एवं माम् आपादयितुं न शक्नोति, स्वर्गमात्रात् कृति भवान् इति भवान् आपादयितुं न शक्नोति। तदा सिद्धान्ती वदति तदा स्वयं दोषतमात्मायं कामादिः किं न हीयते। भवता उच्यते तत्र स्वर्गरूपे फले दोषः वर्तते, अतः नेष्यते इति। तर्हि योऽयं दोषः भवता त्यक्तुम् अशक्यः इति पूर्वम् उक्तं कामादिः, सः किं गुणो वा? सः कामादिस्तु दोषतमः। यतः तस्मादेव अनेके अन्ये दोषाः जायन्ते। एवं हि वयं लोके पश्यामः। कश्चित् पुरुषः क्वचित् कर्मणि प्रवर्तते इत्युक्तौ कुतः प्रवर्तते? प्रवृत्तिं प्रति किं कारणम् इति चेत् तत्र न्यायशास्त्रे इदं प्रसिद्धं वर्तते, जानाति इच्छति यतते। प्रथमतः तद्वस्तुविषयकं ज्ञानम् उत्पद्यते, अनन्तरम् इच्छा जायते, अनन्तरं तस्य प्राप्त्यर्थं प्रयत्नः क्रियते। यथा स्वर्गः इति एकं फलं, तच्च फलं तादृशं फलं वर्तते इति ज्ञानम्, अनन्तरं तत् प्राप्तुम् इच्छा, अनन्तरं तस्य प्राप्त्यर्थम् इच्छायाः पूर्त्यर्थं यागादिकर्मानुष्ठानम् इति लोके वर्तते। एवमेव सर्वस्यापि कर्मणः अनुष्ठानात् प्राक् वैदिकं वा भवतु लौकिकं वा कामः इच्छा जायते, अनन्तरमेव प्रवृत्तिः। रागद्वेषयो द्वेषावेव प्रवृत्तिं प्रति कारणम् अथवा निवृत्तिं प्रति कारणम्। यस्मिन् विषये रागः जायते तत्र प्रवर्तते, यस्मिन् विषये द्वेषः जायते ततो निवर्तते। एवञ्च रागद्वेषावेव प्रवृत्तिं प्रति कारणम् इति स्थिते इमौ रागद्वेषावेव सर्वस्यापि कर्मणः कारणम्। अनन्तरं कर्म कृत्वा किं सुखं प्राप्नोति अथवा सर्वात्मना दुःखं निवर्तयति, तदुभयं न सम्भवति। कृतेपि कर्मणि आत्यन्तिकं सुखं न प्राप्यते, आत्यन्तिकी दुःखनिवृत्तिरपि न भवति। तथापि लोकाः प्रवर्तन्ते। तस्मात् सर्वस्यापि इदं द्वयं, रागः द्वेषः, इदं द्वयमेव मूलं। तस्मात् अयं कामादिः दोषतमः इत्युक्तम्। दोषयुक्तत्वात् स्वर्गः
त्याज्यः इति यदि भवता पूर्वपक्षिणा उच्यते तर्हि स्वयं दोषः त्याज्यः इति किमु वक्तव्यम्? क्षयातिशयदोषेण स्वर्गः त्यक्तव्यः दोषयुक्तत्वात् इति भवता उच्यते। तर्हि दोषयुक्तस्य त्यागः कर्तव्यश्चेत् दोषः किमुपादेयः? दोषस्तु अवश्यं त्यक्तव्यः। दोषयुक्तस्य त्यागे हेयत्वे दोषोऽपि हेयः इति कैमुतिकन्यायेन सिद्ध्यति इति वदति। दोषयुक्तत्वेन स्वर्गादेस्त्याज्यत्वे सकलपुरुषार्थविघातकत्वेन अतीव दोषरूपस्य कामादेः सकलपुरुषार्थविघातकः भवति अयं कामादिः दोषः। यतः तत्र धर्मार्थकाममोक्षाख्यानां चतुर्विधपुरुषार्थानां मध्ये मोक्षः पुरुषार्थः परमपुरुषार्थः, एवं धर्मः एवं अर्थोऽपि कश्चन पुरुषार्थः। किन्तु कामः एकः वर्तते चेत् तदानीं सः धर्ममार्गे न प्रवर्तते, सः अधर्मे मार्गे एनं नयति। अनन्तरम् अर्थमपि सः सर्वात्मना सम्पादितुं न शक्नोति, धर्मोऽपि नष्टो भवति, मोक्षस्तु दुरापास्तः। तस्मात् अत एव पूर्वम् एकः श्लोकः उक्तः, एतदुभयम् अवश्यं हातव्यं, कामः क्रोधः। शक्नोति हैव यः सोढुं प्राक्शरीर विमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तस्य सुखी नरः। एवं द्वितीयाध्यायेऽपि तत्र उक्तम्, आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा, काम एष क्रोध एष रजोगुणसमुद्भवः इत्यादिना कामस्य अत्यन्तं हेयत्वं भगवता प्रतिपादितं। तस्मात् पाप्मानं प्रजहिह्येनं कामरूपं दुरासदम् इत्यादिकमपि उक्तम्। एवं दोषतमस्य अस्य कामादेः त्यागः सुतरां भवेदेव। स्वर्गः हेयः इति यदा चिन्त्यते तर्हि कामोऽपि सुतरां हेयः। पुनः शङ्कते, ननु वैराग्यादिसम्पादनेन अत्यन्त अनर्थहेतोः कामादेः त्यक्तत्वात् ऐहिकभोगमात्रोपयोगी कामाद्यभ्युपगमे को दोषः इत्याशङ्क्याः। एवं शङ्का क्रियते, वैराग्यादिसम्पादनेन अत्यन्त अनर्थहेतोः कामादेः त्यक्तत्वात्। सत्यं कामः सर्वस्यापि अनर्थहेतुः, किन्तु किमर्थं जनाः प्रवर्तन्ते कर्मणि सुखप्राप्त्यर्थं? सुखञ्च स्वर्गसुखम् उत्कृष्टं सुखं, तत्र वैराग्यं वर्तते, स्वर्गे एव वैराग्यमस्ति। तस्मात् स्वर्गसाधनेषु यागादिकर्मसु न प्रवर्तते, तथा विरक्तिः जाता। अर्थात् आमुष्मिक स्वर्गरूपे फले विरक्तिर्जाता, तेन यागादिकर्म नानुतिष्ठति। अतः सः कामः त्यक्तः भवतु नाम। तथापि ऐहिकभोगमात्रोपयोगी कामाद्यभ्युपगमे को दोषः? सः महान् कामः वर्तते। कः? यः स्वर्गविषयकः कामः, स तु त्यक्तः। तर्हि ऐहिकभोगमात्रोपयोगी कामाद्यभ्युपगमे, अस्मिन् लोके भोगार्थं यः कामः अपेक्षितः, न कामः ज्ञानोत्पत्तिं प्रति प्रतिबन्धकः भवति इति तु न वक्तव्यं, यतः ज्ञानं तु प्राप्तं। तर्हि ज्ञानप्राप्तेः पश्चात् इहलोके विद्यमानानां सुखानां प्राप्त्यर्थं यदि कामः वर्तते, तस्य स्वीकारः भवतु, का हानिः? अतः ज्ञानी खलु। एवञ्च पूर्वपक्षिणः अयम् आशयः, ज्ञानी इति कृत्वा यदि कामादयः तस्य वर्तन्ते तर्हि न दोषाय, यतः सः ज्ञानी महापुरुषः। लोकेऽपि उच्यते, कश्चन महापुरुषः अस्ति, महान् नेता वर्तते, राजा, मन्त्री, अधिकारी। तेषां तस्मिन् पदे स्थितत्वात् ते यत्किञ्चित् कर्तुं शक्नुवन्ति। अयं तु तथा तादृशः नेता वर्तते, यत्किञ्चित् कर्तुं शक्नोति। अतः तेन विधिः पालनीयः, एवं निषेधोऽपि अनुसरणीयः। अर्थात् निषिद्धं कर्म त्यक्तव्यमिति नास्ति, अयं तु महान् वर्तते इति व्यवहारः। तद्वत् ज्ञानी तु महान् पुरुषः,
तर्हि तस्य यदि कामादिदोषाः भवन्ति तर्हि तत् त्यक्तव्यमिति आग्रहो मास्तु, तस्य स्वीकारे दोषो नास्ति इति तस्य आशयः। तदा वदति सिद्धान्ती, तत्त्वं बुद्ध्वापि कामादीन् निःशेषं न जहासि चेत् यथेष्टाचरणं ते स्यात् कर्मशास्त्रातिलङ्घिनः। तदा सिद्धान्ती वदति, एतत्तु बहु विचित्रं वर्तते। यतः तत्त्वज्ञानम् इति तु सर्वैः पुरुषैः अवश्यं प्राप्तव्यम् एकम् उत्कृष्टं फलम्, अत्यन्त बहुजन्मार्जित सुकृत फलभूतं तत्, महता प्रयत्नेन प्राप्तं तत्त्वज्ञानं। तत् तत्त्वज्ञानम् अस्ति चेदपि तत्त्वं बुद्ध्वापि ज्ञात्वापि कामादीन् निःशेषं न जहासि चेत्, निःशेषं शेषो यथा न स्यात् तथा सर्वात्मना कामादीनां त्यागे यदि तव मतिः नास्ति, त्यागः न भवते न रोचते चेत्, तर्हि तत्त्वज्ञानोत्तरं कामादिवशात् यत्किञ्चित् कर्तुं शक्नोति तद्विहितमेव भवेदिति न। एवञ्च विहितं करणीयम् अथवा प्रतिषिद्धं त्यक्तव्यमिति नास्ति। तर्हि कामादिदोषवशात् यथेष्टाचरणं यदिच्छति तत् करोति, तद्विहितं वा प्रतिषिद्धं वा इति अविचार्य स्व इष्टम् अनुसृत्य करोति चेत् तर्हि यथेष्टाचरणम्, एतत्तु यथेष्टाचरणं शास्त्रे कुत्रापि नैव अनुमतम्। यद्यपि स्वर्गादिफलप्राप्तिः उक्ता, अर्थात् स्वर्गादिफलप्राप्तये कर्मरूपं साधनमुक्तं, तत्रापि सुखं कथं प्राप्तव्यं? शास्त्रीयेण मार्गेण सुखं प्राप्तव्यं। यजेत स्वर्गकाम इति श्रुतेः कोऽर्थः? सुखं तु सर्वैः अवश्यम् इष्यते, सुखं मे भूयात् दुःखं मे मनादपि मा भूत् इति सर्वेषाम् इच्छा भवति। किन्तु तत्र शास्त्रं किं करोति? अनेन विधानेन सुखं प्राप्यताम्, यजेत स्वर्गकामः। शास्त्रविहितं कर्म कृत्वा सुखं प्राप्तव्यं, सुखं नैव प्राप्तव्यमिति शास्त्रं न वदति। तावता सुखप्राप्त्यर्थं यथा चार्वाकदर्शने उच्यते, ऋणं कृत्वा यावज्जीवं सुखं जीवेत् ऋणं कृत्वा घृतं पिबेत् इत्युच्यते खलु, तेन मार्गेण न गन्तव्यं, किन्तु शास्त्रीयं कर्म कृत्वा सुखं प्राप्तव्यम् इति शास्त्रस्य आदेशः। प्रकृते तु यदि कामादिदोषाः सन्ति चेत् सन्तु नाम ते इष्यन्ते, सः न दोषाय इति उच्यते, तर्हि कामादिदोषवशात् यथेष्टाचरणम् आपद्यते। यथेष्टाचरणं ते स्यात् कर्मशास्त्र अतिलङ्घिनः। कर्मशास्त्रं नाम एतत् कर्म कर्तव्यम् इति विधिः, एतं न कर्तव्यमिति निषेधः, तस्य उल्लङ्घनं कृतं स्यात्। तत्त्ववित्वाभिमानेन विधिनिषेधशास्त्रमतिक्रम्य कामाद्यधीनतया वर्तमानस्य तव यथेष्टाचरणं स्यात् इत्यर्थः। यथेष्टाचरणं शास्त्रे नैव अनुमतम्। अस्तु को दोषः इत्याशङ्क्य एवमपि वदेत्। एवमपि नाम यथेष्टाचरणं भवतु नाम ज्ञानी खलु, अतः यथेष्टाचरणं भवति चेत् को दोषः इति चेत् तदनिष्टत्वप्रतिपादनपरं सुरेश्वराचार्यवचनम् उदाहरति। यथेष्टाचरणं तु अत्यन्तमेव अनिष्टम् इति सुरेश्वराचार्यैः नैष्कर्म्यसिद्धौ उक्तं, तद्वचनं यः उदाहरन्ति ग्रन्थकाराः। किं तद्वचनं? बुद्धाद्वैतस्वतत्वस्य यथेष्टाचरणं यदि शुनां तत्त्वदृशाञ्चैव को भेदो शुचिभक्षणे। यदि ज्ञानी भूत्वा कश्चित् यथेष्टम् आचरति तर्हि तस्य अत्यन्तमेव विवेकहीनस्य शुनकादेः यः व्यवहारः, तेषां व्यवहारः ज्ञानिनः व्यवहारः, नयोः भेदः एव न स्यात्। ज्ञाने तु तादृशः वर्तते यः कदापि एतादृशम् अविवेकपुरस्सरं व्यवहारं न करोति, किन्तु यथेष्टाचरणं भवति चेत् तयोः को भेदः? बुद्धाद्वैतस्वतत्वस्य बहुव्रीहिसमासः, बुद्धम् अद्वैतरूपं यत् स्वतत्वं स्वस्वरूपं येन
बुद्धम् अद्वैत स्वतत्वम् अद्वैत स्वरूपं ब्रह्म येन सः बुद्धाद्वैत स्वतत्वः ज्ञानी तत्त्ववित् इत्यर्थः। तस्य यथेष्टाचरणं यदि स्यात् तर्हि अशुचिभक्षणादिकमपि स्यात्। कामादिदोषवशात् यथेष्टमाचरति। यथेष्टमाचरति इत्युक्तौ यथा अन्ये पशवः यथेष्टमाचरन्ति, अशुचिं भक्षन्ति, तेषां तु भक्ष्याभक्षविवेकः नास्ति। एवं कर्तव्याकर्तव्यविवेको नास्ति, शुचि अशुचिविवेको नास्ति। तर्हि तद्वदेव अस्य ज्ञानमपि व्यवहारः स्यात्, अशुचिभक्षणादिकमपि स्यात्। तथा सति शुनां तत्त्वदृशाञ्चैव न कोऽपि विशेषः स्यात्। तर्हि तत्त्वज्ञानप्राप्त्यर्थमेव सर्वाण्यपि शास्त्राणि, सर्वे वेदान्ताः अर्थात् सर्वाणि शास्त्राणि प्रवृत्तानि सन्ति। इदानीं तत्त्वज्ञानं प्राप्य सः ज्ञानी यथेष्टम् आचरति चेत् तर्हि पूर्वस्मादपि अत्यन्तं निकृष्टां गतिं सः प्राप्तो भवति। एतावता किम् अनिष्टमापादितम् इत्याशङ्क्य सोपहासम् उत्तरमाह। यः ज्ञानी सः यथेष्टम् आचरति इत्यनेन प्रकृते तदुपरि किम् अनिष्टम् आपादितं? सत्यं ज्ञानी यथेष्टम् आचरति, स तु ज्ञानी वर्तते, स तु अवश्यम् अग्रे सर्वात्मना दुःखात् निवृत्तो भूत्वा स्वस्वरूपे भूत ब्रह्मात्मना तिष्ठति, सुखस्वरूपेण तिष्ठति। अनिष्टं किमागतम् एतावता इति चेत् तदा वदति बोधात् पुरा मनोदोषमात्रात् क्लिष्णास्यथाधुना अशेषलोकनिन्दा चेत्यहो ते बोधवैभवम्। तर्हि ज्ञानं प्राप्य किं सिद्धं, किं साधितं? विपरीतमेव जातम्। रोगनिवृत्त्यर्थम् औषधं स्वीक्रियते अथवा वैद्यः चिकित्सां करोति, तेन औषधसेवनेन चिकित्सया वा रोगी म्रियते इति चेत् अर्थात् सः औषधसेवनाभावे कदाचित् जीवेन्न वा, किन्तु औषधसेवनेन मृतः। तर्हि औषधसेवनं जीवनस्य हेतुः न जातः। तद्वत् प्रकृते तेन कृतकृत्यता सम्पादनाय मोक्षः प्राप्तव्यः, ज्ञानञ्च प्राप्तव्यम्। तदुत्तरं यथेष्टाचरणं भवति चेत् तर्हि महदनिष्टम्। बोधात् पुरा मनोदोषमात्रात् क्लिष्णास्यथाधुना अशेषलोकनिन्दा चेत्यहो ते बोधवैभवम्। अत्र इदमपि ज्ञातव्यम्, एवं कश्चन ज्ञानी भवति वा? एवं नाम ज्ञानी भूत्वा, ज्ञानी तु ज्ञानी, तर्हि सः कामादिदोषः मया त्यक्तुं न शक्यते अथवा कामादिदोषाणां सत्त्वे न कापि हानिः इति वदति वा इति चेत् तथा अभिप्रायो न। कुतः कामादिदोषाः ज्ञानिनि पुरुषे न भवन्ति, न भवेयुः इति ग्रन्थकारः कञ्चित् पूर्वपक्षं संस्थाप्य परिहारं वदति। ज्ञानी भूत्वा तथा व्यवहरति कश्चिदिति न, किन्तु तथा नैव व्यवहरेत् इति स्मार्यते। व्यवहरति वा इति चेत् न व्यवहरति। कुतः न व्यवहरति इति चेत् ज्ञानं तु महत्पुण्यसाध्यं फलं वर्तते। महत्पुण्यसाध्यम् इत्युक्तौ महत्पुण्यप्राप्तये महत्कर्म तेन पूर्वम् अनुष्ठितं। महत्कर्म नाम शास्त्रेण विहितं कर्म। तर्हि पूर्वं शास्त्रेण विहितस्य कर्मणः अनुष्ठानात्, पूर्वं नाम ज्ञानोत्पत्तेः पूर्वं, ज्ञानोत्पत्तेः पूर्वं यः आजीवनं शास्त्रविहितं कर्म अनुष्ठितवान् स इदानीं कथं विपरीतमाचरति? पूर्वसंस्कारवशात् पूर्वं यदनुष्ठितं तेन तदेव तस्य अनुवर्तते। पूर्वं विहितकर्मणाम् अनुष्ठानात् प्रतिषिद्धकर्मणाञ्च त्यागात् इहापि तत् तथैव भवति। विहितं कर्म सः अनुतिष्ठति, अनुतिष्ठेदिति विधिर्नास्ति। ज्ञानी इच्छति चेत् करोति अथवा न करोति। किन्तु यदि सः कर्म करोति
संस्कारवशात् शास्त्रविहितमेव करोति, तथैव शास्त्रेण निषिद्धं न करोति। तस्मात् अयमुत्र एकः श्लोकः उदाहृतः, किञ्च पुण्यरतः पूर्वं ज्ञानमाप्नोति नान्यथा पश्चाच्च तद्वासनया पुण्यमेव करोत्यसौ। पूर्वम् अयं पुण्यरतः आसीत्। पुण्यरतः नाम ज्ञानप्राप्त्यर्थं चित्तशुद्धिरपेक्षिता, चित्तशुद्ध्यर्थं कर्म अपेक्षितम्, अतः तत् कर्म पूर्वं तेन कृतम्। पश्चाच्च तद्वासनया पुण्यमेव करोति। पूर्वकृत सत्कर्मानुष्ठान वासनया पश्चादपि तथैव करोति। एतदत्र उक्तं किम् आसीत् प्रकृते इति चेत् महदरिष्टं भवति यथेष्टाचरणे इति उक्तं। तर्हि तत् महदरिष्टं कीदृशं भवति? पूर्वापेक्षया अत्यन्तमेव इदानीं दुःखस्य आधिक्यं। पूर्वम् एकं दुःखमासीत्। बोधात् पुरा मनोदोषमात्रात् क्लिश्नास्यथाग्ना। तत्त्वज्ञानात् पूर्वम् एकः क्लेशः, सः महान् क्लेशः एव सोऽपि। कः सः इत्युक्तौ मनोदोषः। सर्वस्यापि दोषस्य आश्रयः वर्तते मनः। अत एव मन एव मनुष्याणां कारणं बन्धमोक्षयोः। यावन्तः दोषाः सन्ति ते सर्वेपि, दोषाः इत्युक्तौ कामादयः, ते सर्वेपि मनस्येव भवन्ति। अतः मनोगतदोषवशात् सः पूर्वं महान्तं क्लेशम् अनुभूतवान्। यः कोऽपि क्लेशम् अनुभवितुमेव किमपि कर्म न करोति। सर्वोऽपि जन्तुः सुखमेव इच्छति, किन्तु सुखस्य साधनं किम् इति अज्ञात्वा सुखसाधनत्वभ्रान्त्या दुःखसाधनेष्वेव प्रवर्तते। इष्टं मे भूयात् अनिष्टं मे मा भूत् इत्येव इच्छति, किन्तु भ्रान्त्या किं करोति? अनिष्टजनकं कर्म करोति। तथा च अनिष्टजनकस्य कर्मानुष्ठानस्य मूलं वर्तते मनोगतः दोषः। पूर्वं सः दोषः आसीत् ज्ञानोत्पत्तेः पूर्वं। यतः तदानीं ज्ञानं नास्ति, तेन अविद्या न नष्टा, विद्या तथैव आसीत्, अविद्या कार्याणि आसन्। अथ अधुना, अधुना नाम ज्ञानप्राप्तेः उत्तरम्, अशेषलोकनिन्दा च इदानीमपि कामादयः अनुवर्तन्ते चेत् तर्हि कामादिदोषप्रयुक्तः क्लेशः एकः, सः पूर्वदेव अस्ति। अशेषलोकनिन्दा च इदानीम् अन्यत् किं भवति? अयं यथेष्टम् आचरति इति कारणेन अन्ये शिष्टाः एनं निन्दन्ति। अतः अयं प्रतिषिद्धं करोति, शुचि अशुच्यादि विवेको नास्ति इत्येवम् अन्ये एनं निन्दन्ति। तथा च ज्ञानप्राप्तेः परं कामादिदोषाः सन्ति, इदानीं पुनः लोकनिन्दा इति अपरः दोषः। तर्हि अहो ते बोधवैभवम् इति उपासना। तर्हि भवतः तत्त्वज्ञानस्य महत्फलं भोः एतत् उपहासः। अर्थात् तत्त्वज्ञानप्राप्त्या अनिष्टमेव किञ्चिदागतं, न तु इष्टं साधितं। तस्मात् कामादिदोषाणां अवश्यं त्यागः भवेत्। ततः तत्त्वज्ञानोदयात् प्राक् कामक्रोधादि चित्तदोषैस्तव क्लेशः अभूत्, इदानीं तु सर्वलोकनिन्दामपि सहस्व इति क्लेशद्वैगुण्यमिति भावः इति व्याख्याने वर्तते। तर्हि किं कर्तव्यम् इत्यतः विड्वराहादितुल्यत्वम् आकाङ्क्षीस्तत्त्वविद्भवान् सर्वधी दोषसन्त्यागात् लोकैः पूज्यस्व देववत्। सर्वोत्कर्ष हेतु ज्ञानवान् त्वं कामादित्याग अशक्तत्वेन सर्व अधर्म सर्वाधम विड्वराहादि साम्यं माकाङ्क्षी। अतः किं कर्तव्यमिति पृष्टं खलु, उत्तरम् उच्यते विड्वराहादितुल्यत्वं माकाङ्क्षी। विड्वराहो नाम यः वराहः सूकरः यः अशुचिं भक्षयति, अत्यन्तम् अधमः पशुः, यथेष्टाचरणं भवति चेत्
यथा विड्वराहः यथेष्टमाचरति तादृश विड्वराहादि साम्यं भवतः आपद्यते। तादृशम् आचरणं तादृशं जन्म वा केनापि नेष्यते, भवतापि नेष्यते खलु। तर्हि यथेष्टाचरणे आग्रहो मास्तु। यथा यथेष्टाचरणे सति विड्वराहादि साम्यमायाति तत् त्वं मा काङ्क्षी, तत्र इच्छां मा कुरु। तत्त्वविद् भवान् सर्वधी दोषसन्त्यागात् लोकैः पूज्यस्व देववत्। तर्हि इदानीं किं कर्तव्यमस्ति? ज्ञानं प्राप्तं, ज्ञानीति कारणेन जनाः तं पूजयन्ति। तत्र तस्याम् अवस्थायां पुनः कामादयः दोषाः सन्ति चेत् पूज्यत्वाद् विहन्येत। तस्मात् सर्वधीदोषसन्त्यागात्, सर्वेषां धीदोषाणां कामादीनां सन्त्यागः कर्तव्यः। तेन पूज्यस्व देववत्, तेन भवान् देववत् पूज्यस्व लोकैः। लोकाः भवन्तं देववत् पूजयन्ति। अयं ज्ञानी, न केवलं ज्ञानी, अस्य रागद्वेषौ न स्तः। ज्ञानी इति लोकाः कथं जानीयुः? कश्चन ज्ञानी वर्तते चेत् तम् अयं ज्ञानी इति कथं लोकाः जानीयुः? सः अहं ज्ञानी इति वदति, अतः सः ज्ञानी इति वा? तर्हि अज्ञानिनोऽपि अहं ज्ञानी इति वदन्तः ज्ञानिनो भवेयुः। यः अहं ज्ञानी इति वदति सः अज्ञानी, यतः ज्ञानी तु अहं ज्ञानी इति न वदति। तर्हि ज्ञानी कः अज्ञानी कः, कथमत्र निर्णयः इति चेत् तस्य प्रवृत्त्या एव लोकाः तं ज्ञातुं शक्नुवन्ति। अयं ज्ञानी वा अज्ञानी वा इति तत्रैव निर्णयितुं शक्यते। यदि तस्य रागद्वेषौ स्तः तर्हि सः ज्ञानी इति वक्तुं न शक्यते। रागद्वेषौ न स्तः तर्हि सः ज्ञानी। अत एव तस्य लक्षणानि पृष्टानि अर्जुनेन। तदा न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति इत्यादिना लक्षणमुक्तं गीतायां। सः किमपि न द्वेष्टि, समलोष्टाश्मकाञ्चनः, यदृच्छालाभसन्तुष्टः, इदं मे भूयादिति नेच्छति, इदं किमर्थम् आगतम् इति आगते द्वेषं न करोति। एवं ज्ञानिनः यः व्यवहारः तं दृष्ट्वैव सः ज्ञानी वा अज्ञानी वा इति ज्ञातुं शक्यते। अतः कामादिदोषत्यागे सति अयं ज्ञानी इति अन्येपि ज्ञातुं शक्नुवन्ति। रागः एकः गतश्चेत् स एव कामः इति पूर्वमुक्तः। तर्हि महत् कर्म अनुष्ठितं, महत् फलं सिद्धम् इत्यर्थः। अतः स एव सर्वस्यापि अनर्थस्य हेतुः। स एव निवृत्तश्चेत् किमन्यत् वर्तते, सः सर्वैः पूज्यः भवति। अत एव अन्यत्र सुभाषितकारः वदति, आशाया ये दासाः ते दासाः सर्वलोकस्य। ये आशायाः दासाः ते आशायाः पूर्त्यर्थं बहुत्र अटन्ति, बहुविधं कर्म कुर्वन्ति, बहूनां सेवां कुर्वन्ति, दासाः भवन्ति। आशा परिपूर्णाय सर्वेषां दासत्वं तैः अनुभवितव्यम्। एतद्विपरीततया आशा येषां दासी, आशा एव यदि तेषां दासी भवति तर्हि आशा येषां दासी तेषां दासायते लोकः। आशा एव दासी जाता येषाम्, अर्थात् रागः कामः यस्य नास्ति, अकामः, तर्हि तस्य पूजां कुर्वन्ति सर्वेपि लोकाः। सर्वेपि लोकाः तस्य दासाः भवन्ति। तस्मात् सर्वधीदोषसन्त्यागात् लोकैः पूज्यस्व देववत्। कामादिदोषाणां त्यागे कृते सति लोकाः यथा देवान् पूजयन्ति तद्वत् ज्ञानिनम् अपि पूजयन्ति। अनन्तरं काम्यादिदोषदृष्ट्याद्याः कामादित्यागहेतवः प्रसिद्धा मोक्षशास्त्रेषु तानं निश्चि सुखी भव। एवं प्रश्नः क्रियते, तत्यागोपायः कामः कथं त्यक्तव्यः? अयं कश्चन महान् प्रश्नः। कामः आगच्छतु आगच्छतु इति केनापि आह्वानं कृतम्, अतः कामः मनसि आगतः उद्भूतः इति न, स्वयमेव कामः उद्भवति।
तर्हि कामानां त्यागः कथम्? तत्र वदन्ति ग्रन्थकाराः काम्यादिदोषदृष्ट्याद्याः कामादित्यागहेतवः। किमर्थं कामः जायते इति चेत् तेन मम सुखं जायते इति बुद्धिः अर्थात् भ्रान्तिः। तेन मम किञ्चिदिष्टम् उत्पद्यते, अनिष्टम् उत्पद्यते वस्तुगत्या, किन्तु तदज्ञात्वा तत् इष्टसाधनमिति भ्रान्त्या अनिष्टसाधनेषु प्रवर्तते। तत्र गुणः अस्ति इति मन्यते। गुणः कः? सुखजनकत्वम्। दोषः वर्तते इति न जानाति। दोषः यद्यपि वर्तते तथापि न जानाति। अतः यदि तत्र सः दोषं पश्यति ततः परं तत् नेच्छति। काम्यादिदोषदृष्ट्या काम्यादिषु नाम काम्येषु विषयेषु ये कामस्य विषयाः, कामनायाः विषयाः, तत्र दोषः वर्तते इति यदि सः पश्यति तर्हि तत् काम्यं सः नेच्छति, कामः नोद्भवति। इदं मास्तु। यथा किमपि वयं स्वादिष्टं भक्ष्यं पश्यामः, तद् भक्षयितुम् इच्छा जायते, स एव कामः। किन्तु तस्मिन् भक्ष्ये कीटादयः प्रविष्टाः इति यदि ज्ञायन्ते तर्हि तत्र इच्छा ततः परम् इच्छा न जायते। एवमेव सर्वत्रापि सुखसाधनेषु यदि दोषं पश्यति तर्हि पुनः तत्र इच्छा न जायते। लोके एवं हि पश्यामः, इदं मे इष्टं, धनम् इष्टं, पत्नी इष्टा, एवम् अन्यदन्यदपि। किन्तु शास्त्रोक्तरीत्या तत्र तेषु सर्वेषु काम्येषु दोषः द्रष्टव्यः। कथं द्रष्टव्यः? मोक्षशास्त्रे अयमेव महान् विषयः। मोक्षशास्त्रे उपनिषत्सु वा अन्यत्र स्मृतौ पुराणे भारते सर्वत्रापि तत्र दोषं पश्येत्। जन्मवृत्तुजराव्याधि दुःखदोषान् दर्शनम् इत्युक्तं गीतायां। ये काम्याः विषयाः तेषु दोषः द्रष्टव्यः, अर्थात् दोषः वर्तते इति ज्ञातव्यम्। यथा अर्थः धनमिति पूर्वमुक्तम्, अर्थमनर्थं भावय नित्यं नास्ति ततः सुख लेशः सत्यम् इत्युच्यते। दोषदृष्टिः। पुत्रादपि धनभाजां भीतिः सर्वत्रेषा विहिता रीतिः इत्युच्यते। एवम् अर्थेभ्यः किं सुखं वर्तते, महत् कष्टमस्ति इति वदति। यथा अर्थानाम् अर्जने दुःखम्, अर्जितानां च पालने। अर्थानाम् अर्जने दुःखम्, धनं प्राप्तव्यम् इत्युक्तौ तत्र महान् श्रमो भवति, दुःखं जायते। अर्जितानां च पालने, अर्जितं रक्षणीयं खलु, अन्यथा तु चोराः आयान्ति, स्वीकुर्वन्ति। अतः रक्षितं धनं, धनस्य रक्षणमपि कर्तव्यम्। आये दुःखं, प्रागुक्तरीत्या अर्थस्य प्राप्तौ यः श्रमः भवति तेन महत् दुःखम्, आये दुःखं, व्यये दुःखं। यदि अर्जितं रक्षितं च तद् धनं केनापि कारणेन क्वचित् व्ययीक्रियते तर्हि धनस्य व्ययः जातः खलु इति महती चिन्ता, महत् दुःखं भवति। एवञ्च आये दुःखं, व्यये दुःखं, धिगर्थाः धिक्लेशाः अर्थसञ्चयाः। अर्थात् धन प्रयुक्तम् इदं दुःखं मा भूत्। एवम् अन्येपि यावन्तः प्रियाः इति, पत्नी वा स्त्री वा, तत्र कठोपनिषदि यथा उक्तं नचिकेतसा सर्वेन्द्रियाणां जरयन्ति तेजः इत्यादिना, अनन्तरम् अपि सर्वं जीवितम् अल्पमेव, जीवनमेव नित्यं, तर्हि भवता दीयमानं सुखसाधनं कृत्वा अहं किं कुर्याम् इत्येवं ये मोक्षशास्त्रेषु कामादित्यागहेतवः उक्ताः तान् अन्विष्य सुखी भव। तत्र दोषदृष्टिं प्राप्य ते दुष्टाः दोषयुक्ताः इति ज्ञात्वा, तथा ज्ञाने सति पुनः कामो न जायते तर्हि कामस्य त्यागात् सुखी भव। काम्याः कामनाविषयाः स्रगादयः
आद स्रगादयः येषां देश्यादीनां ते काम्यादयः तेषाञ्च ये दोषाः ते इति चेत् अनित्यत्वम् एवं सातिशयत्वम् इति पूर्वं यदुक्तमस्ति तेषां दृष्टिः अवलोकनम् आद्यं येषां कामस्वरूपविचारादीनां ते तथोक्ताः कामादित्यागहेतवः इत्युक्तं कामादित्यागहेतवः के काम्यादिदोषदृष्टिः इत्याद्याः अन्येपि येन येन कारणेन कामत्यागो भवति ते सर्वे कामादित्यागहेतुत्वे प्रमाणमाः प्रसिद्धा इति भवतु ततः किमायातम् इत्युताः तानन्विष्य सुखी भव। अतः मोक्षशास्त्रं पुनः पुनः पठित्वा काम्येषु विषयेषु दोषं ज्ञात्वा दुष्टेषु तेषु इच्छा यथा न स्यात् तथा कर्तव्यम्। दोषदृष्टिः वर्धते चेत् तर्हि कामः न्यूनो भवति। तेन कामानां त्यागे सुखी भवति, कामानां सत्त्वे दुःखी। कामान्यः कामयते मन्यमानः स कामभिर्जायते तत्र तत्र इत्युक्तं मुण्डकोपनिषत्। अस्तु, एतावता इमं श्लोकं समापयामः। अग्रे त्यज्यतामेष कामादिः इति वर्तते, अनन्तरं पश्यामः। किं प्रष्टुमिच्छन्ति? प्रश्नाः सन्ति चेत् पृच्छन्तु। मङ्गलं कः करोति? मङ्गलं करोतु। सुदीप खलु? श्रूयते खलु? आं महोदय, श्रूयते। अस्तु, आरम्भं करोतु। नमः श्रीशङ्करानन्द गुरुपादाम्बुजन्मने सविलासमहामोह ग्राहग्रासैककर्मणे। ॐ शान्ति शान्ति शान्तिः। हरिः ओं तत्सत्। श्रीरामकृष्णार्पणमस्तु। अस्तु, श्वः अनुवर्तयामः। आं महोदय, नमो नमः। अस्तु। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्या स्वरूपान्ता सा